नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 15तमः श्लोकः अहम् अत्र पठामि। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। अथ श्लोकस्य पदच्छेदः। यं हि न व्यथयन्ति एते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सः अमृतत्वाय कल्पते। अथ अस्य अन्वयः। हे पुरुषर्षभ, एते समदुःखसुखं धीरं यं पुरुषं न व्यथयन्ति सः अमृतत्वाय कल्पते हि। अथ श्लोकस्य अस्य सारांशः। हे पुरुषः श्रेष्ठ अर्जुन, इत्थम् इन्द्रियाणां विषयसम्बन्धिनः सुखदुःखान् समत्वेन चिन्तयन्तं विवेकिनं पुरुषं व्यसने न पात्रीभूतं भवति सः पुरुषः मोक्षार्थं योग्यश्च भवति। धन्यवादः।